यानि भूतानि समागतानि बुम्मानि वायानि वान्तरिक्षे स्वम्भेव भूता सुमना भवन्तु अतोऽपि सक्काच्च सुनन्तु भासितं तस्मै भूतानि समेत सब्बे मित्तं करोत मानुषीया पजाय दिवाचरान्तो च हरन्ति ये बलिं तस्मै निरक्कत अपमत्तायं किञ्चिवित्तं इदवाहुरं वा सग्गेषु आयं रत्नं पनीतं ननो समम् अत्ति तथागतेन इदं विबुद्धे रत्नं पनीतं एतेन सच्चेन सुवत्तियोतु खयं विरागं अमृतं पनीतं यदा जगासक्यमुनि समाहितो न तेन धम्मेन समाप्ति किञ्चिदं पिदं रत्नं पनीतं एतेन सच्चेन सुवत्तियोतु यं बुद्धसेट्टो परिवन्नयि शुचिं समाधिमानन्तरिकं समाधिना तेन समो न विज्जति इदं पिदं मे रत्नं पनीतं एतेन सच्चेन सुवत्तियोतु ये पुग्गला अट्टशतं पसत्ता चत्तारि एतानि युगानि यन्ति ते दक्षिणेया सुगतस्य शावका एतेषु दिनानि महाफलानि इदं पिसङ्गे रत्नं पनीतं एतेन सच्चेन सुवत्तियोतु ये सुपयन्ता मनसा दल्लेन निक्कामिनो गौतमशासनं नीते पत्तिपन्ता अमृतं विगाह्य लब्धामुदा निम्बुतिं भुञ्जमाना इदं पिसङ्गे रत्नं पनीतं एतेन सच्चेन सुवत्तियोतु यतीन्द्रकीलो पटविंसितोऽसिया चतुर्भिवातेभिः ततोपमं सम्पुरिसं वदामि यो आर्य सज्जानि अवेच्च पश्यति इदं पिसङ्गे रत्नं पनीतं एतेन सच्चेन सुवत्तियोतु आर्य सच्चानि विभावयन्ति गम्भीरपण्येन
सुदेशितानि किञ्चापि ते अन्ति भुसाप्पमत्तान ते भवङ्गट्टमङ्गादियन्ति इदम्पि सङ्गे रत्नं पनीतं एतेन सच्चेन सुअत्रियोतु स्वावत्सदर्शन सम्पदाय तया सुधम्माजयिता भवन्ति सक्काय दिट्टि विचिकित्सितं च शीलब्धं वापि यदत्ति किञ्चित् चतुर्पाये च विप्रमुक्तो चचाविटानानि अपमोक्षयितुम् इदम्पि सङ्गे रत्नं पनीतं एतेन सच्चेन सुअत्रियोतु किञ्चापि शोकं करोति पापकं कायेन वाचा उदचेतसा वा अबभ्वसोतस्य पटिच्चादाय अबभ्वतादिट्टपदस्य उत्ता इदम्पि सङ्गे रत्नं पनीतं एतेन सच्चेन सुअत्रियोतु वनप्पगुम्बे यथा पुष्पितग्गे गिम्मानमासे पटमस्मिन् गिम्मे ततोपमं धम्मवरं आदेशैर्निब्बानगामिं परमं निधाय इदम्पि बुद्धेरत्नं पनीतं एतेन सच्चेन सुअत्रियोतु वरो वरण्यो वरदो वरारो अनुत्तरो धम्मवरं आदेशैर्निब्बानगामिं बुद्धेरत्नं पनीतं एतेन सच्चेन सुअत्रियोतु कीनं पुराणं नवं संभवं विरक्तचित्ता आयतिके भवन्मिं ते कीन बीजा अविरुल्लिच्छन्दानिब्बन्ति धीरा यतायं प्रदीपो इदम्पि सङ्गे रत्नं पनीतं एतेन सच्चेन सुअत्रियोतु यानि भूतानि समागतानि ब्रह्माणि वायानिव अन्तरिक्षे तथागतं देवमनुष्यपूजितं बुद्धं नमस्सामि सुअत्रियोतु यानि भूतानि समागतानि ब्रह्माणि वायानिव अन्तरिक्षे तथागतं देवमनुष्यपूजितं धम्मं नमस्सामि सुअत्रियोतु यानि भूतानि समागतानि ब्रह्माणि वायानिव अन्तरिक्षे तथागतं
දේව මනුස්ස පූජිතං සංඝං නමස්සාම සුවත්ති හෝතු